ॐ मनो ज्योतिर्जुषतामाजस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्ठं जज्ञगुं समिमन्तधातु विश्वे देवास इह मादयन्तामो प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्मा जह्वा इव प्रवया मुज्जिहानाः प्रभानवः सिस्रते नाकमच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। ॐ शिखायै वषट्। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ कवचाय हुं। ॐ विश्वतश्चक्षुरुतविश्वतो मुखो विश्वतो बाहुरुतविश्वतस्पात सम्बाहुभ्यां धमति सम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौषट्। ॐ मानस्तोके तनये मान आयुखि मानो गोखुमानो अश्वे खुरीरिखः मानो वीरान् रुद्रभामिनो वधिर्रेहभिखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधामा त्वमजासि गर्भधामा। गायत्री त्रिष्टुप् जगति अनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः साम्यन्तु त्वा द्विपदाजाश्च तुक्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः साम्यन्तु त्वा सहस्तोमाः सहच्छन्दस आवृताः सह प्रमारिखयः सप्तदैव्याः पूर्वे खां पन्थामनुदिश्य धीरा अन्वालेभिरे रथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीखिनो जज्ञे कृण्वन्ति विदथे क्षुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रजयानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः
मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखे यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यान्ने नीयते भेषुभिर्वाजिन इव हृत्प्रतिष्ठं जदजिरञ्जभिष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतस्पृतवात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्ये सानो यदन्नेनातिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुषः पादोश्च विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयित्पुरुषः पादोषेहा भवत् पुनः ततो भिक्वं व्यक्रामशासनानशने अभि ततो विराजजायत विराजो अधिपुरुषः स जातो अत्यरिच्य तपश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वभूताः संभृतं पृखदाज्यं पशुंस्ताश्चक्रे वायव्यानारण्याग्राम्याश्च जे तस्माद्यज्ञा सर्वभूतरिचाः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावो जज्ञिरे तस्माज्जाता अजावयः तञ्जर्यं बर्हि क्षिप्रौक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत पदभ्यां भूमिर्दिशाः श्रोत्रात् तथा लोकाम् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इदमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधाः कृताः देवा यद्यज्ञन्तन्वाना अवसनन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते
तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतश्रुभुवनानि विश्वा यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन् जस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा आसन्वासे श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तम् इष्णन्निखाण मुम इखाण सर्वलोकम् इखाण हरिः ॐ आसुः शिशानो वृषभो न भीमो घनाघनः क्षोभणश्च रेखणीनां संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयस्साकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना जुत्कारेण दुश्यवनेन धिष्णुना तदिन्द्रेण जयत तत्सहध्वं युधो नर इखुहस्ते न वृषणा स इखुहस्तैः सनिखङ्गिभिर्वशी संसृष्टा सयुध इन्द्रो गणेन सगुंसृष्टजित्सो मापाबाहु सर्धुग्रधन्वा प्रतिहिताभिधस्ता बृहस्पते परिदीया रथेन रक्षोहामित्राम् अपबाधमानः प्रभञ्जन्सेनाः प्रमृणो जुधा जयन्नस्माकमेध्यभितारथानां बलविजयाय स्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाजैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदङ्गो विदं वज्र बाहुञ्जयन्तमजमप्रमृणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायो अनुसगुंरभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुश्यवनः पृतनाखाडयुध्योऽस्माकगुंसेना अवतु प्रेयुत्सु इंद्र आसानेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जति नाञ्जयन्तीनां मरुतो जन्त्वग्रम् इन्द्रस्य विष्णो वारुणस्य राज्ञ आदित्यानां मरुता गुंसर्ध उग्रम् महामनसां भुवनस्य वानां घोखो देवानां जयतामुदस्थात् उद्धरेखयमघवन्नायुधानुत्सत्वनां मामकानां मनागुंसि उद्भित्रहन्वाजिनां वाजिनान्युद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते खुध्वजे खुस्माकं जाइखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यपवे परेहि अभिप्रेहि निर्दहरिषु शोकैरन्धेन मित्रास्तमसा सचन्ताम् अवसृष्टा परापत सर्वे ब्रह्मसगुंसिते गच्छामित्रान् प्रपद्य स्वमामि खाङ्कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म गच्छतु उग्रा वः सन्तु बाहवो नाधिक्या यथा सथ असौजासेना मरुतः परेखामभ्यैति न ओजसा स्पर्धमाना ताङ्गुहत तमसा पव्रते न जथामि अन्यो अन्यन्न जानन्न यत्र बाणा
जनाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु हरिः ॐ बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्दधद्यज्ञपता वविहृतं वातजूतो जो अभिरक्षत्मना प्रजाः पुपोख पुरुधाभिराजति उदुत्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेन पावकचक्षसा भुरण्यन्तं जना अनुत्वं वरुण पश्यसि दैव्या वध्वर्यु आगतगुं रथेन सूर्यत्वचा मध्वा यज्ञगुं समञ्जाथे तं प्रत्नथायं वेनश्चित्रं देवानां तं प्रत्नथा पूर्वथा विश्वथे मथा ज्येष्ठता तिं बर्हि खदगुं स्वर्विदं प्रतीचीनं वृजनन्दो हसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्पुष्णिगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशून्नव्यपरामतिभिरिहन्ति चित्रं देवानामुदगाधनि कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थुखश्च आनयिडाभिर्विदथे सुषस्तिविश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा जदद्यकच्चवित्रहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते वसे तारानिर्विश्वदर्शतो ज्योतिःकृदसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं सञ्जभार जदेदयुक्तहरितः सधस्थादाद्रात्रिवासस्तनुते शिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्यो रूपस्थे अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरितः सम्भरन्ति बडमहा असि सूर्य बडादित्यमहा असि महस्ते सतो महिमापनस्य ते धा देवमहा असि वत्सूर्यस्रवसा महा असि सत्रा देवमहा असि मह्ना देवानामसुर्जः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम अद्या देवा उदिता सूर्यस्य निरगुंघसः पिप्रीता निरवद्यात् तन्नो मित्रो वरुणो मा हन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो जातिभुवनानि पश्यन् हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रतां कुरुमाहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः
सर्वमिज्जगतयक्ष्मगुं सोमाना असत अधियवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिंश्च सर्वान् जम्भयन् सर्वांश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखागुंहेड इमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथोजे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्न्योर्ज्याम्मा जाश्च ते हस्त इखवः पराता भगवो वप विजयन् धनुः कपर्दिनो विशल्यो बाणवा उत अनिसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो जैखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुधे निशीर्ज शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखि मानो गोखुमानो अस्वे खुरीरिखः मानो वीरान् रुद्रभामिनो बधिर्रेहाभिखमन्तः सदमित्वाह वामहे नमो हिरण्यबाहवे सेनान्यदिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सक्पिञ्जराय त्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्रुषाय व्याधिनेन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिने ककुभाजस्तेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिन इखुधिमते तस्कराणां पतये नमो नमः श्रीकायभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो
धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो यद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याधिनेभ्यो विविध्यन्तिभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमः क्षत्रिभ्यः संग्रहीतभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते जब्बरेखीयसे च नमो वृद्धाय च सबृधे च नमो ग्र्याय च प्रथमाय च नम आसवे चाजिराय च नमः शीघ्राय च शिभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुधन्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नम उर्वर्ज्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आसुखेणाय च सुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिने च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धिष्णवे च प्रमृषाय च नमो निखङ्गिने चेखुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो विध्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय
शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सख्याय च फेन्याय च नमः शिकत्याय च प्रवाह्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः इरिण्याय च प्रपथ्याय च नमो ब्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदज्याय च निवेक्ष्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः पूर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमः एकुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वाह किरीकेभ्यो देवानागुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेखां पशूनां मा भेर्मा रोगमोचनः किञ्चना ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरा महे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनुः शिवा विश्वाः भेखजी शिवा ऋतस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हेतिर्विनक्तु परित्वेखस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुख्वमीढ्वस्तो कायतनयाय मृड मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृतिं वसान आचर पिनाकं बिभ्रदा गहि विकिरद्रव्यलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुंहे तयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां ते खागुंसहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि ते खागुंसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा दिवगुं रुद्रा उपसृताः ते खागुंसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः ते खागुंसहस्रयोजने वधन्वानि तन्मसि जे वृक्षे खुशखपिञ्जरा नीलग्रीवा विलोहिताः ते खागुंसहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते खागुंसहस्रयोजने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृदा आयुर्युधः ते खागुंसहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिनः ते खागुंसहस्रयोजने वधन्वानि तन्मसि जेन्ये कुविभिद्यन्ति पात्रे कुपिबतो जनान्न ते खागुंसहस्रयोजने वधन्वानि तन्मसि ज एतावन्तश्च भूया गुंसश्च दिशो रुद्रावृतस्थिरे ते खागुंसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे खाम्बरे खमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दुःखमोजश्च नो द्वेष्टितमेखाञ्जम्भे दधमः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जे खाम्बात इखवः तेभ्यो
तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मिडयन्तु ते जन्तुक्मो जश्च नो द्वेष्टितमेखाञ्जम्भे दधमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्नमिखवः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मिडयन्तु ते जन्तुक्मो जश्च नो द्वेष्टितमेखाञ्जम्भे दधमः हरिः ॐ वयगुंसोमव्रते तव मनस्तनूखुबिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्राम्बिकया तञ्जुखस्वस्वाहैखते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमहजवदेवं त्र्यम्बकं यथा नो वस्य संस्करद्यथा नः श्रेयसंस्करद्यथा नो व्यवसाय भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजं सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनादितो मुक्षीयमा एतत्ते रुद्रा वसन्तेन परो मुजवतोतिः अवतत धन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्र्यायुखं जमदग्नेः कश्यपस्य त्र्यायुखं जतेवेखुत्र्यायुखं तन्नो अस्तु त्र्यायुखं शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहिगुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासहवांश्च भीगुवाच विक्षिपः स्वाहा अग्निगुंहृदयेन शनिगुंहृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं जग्ना सर्वं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः परिसव्येनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंगिनिकोस्याभ्याम् उग्रं लोहितेन मित्रगुंसौवृतेन रुद्रं दौर्वृतेनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भावस्य कण्ठगुं रुद्रस्यान्तः पार्श्व्यं महादेवस्य जकृच्छर्वस्य वनिष्ठुः पशुपतेः पुरी तत् लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा स्थभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः गुं स्वाहा हरिः ॐ
वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जज्ञेन कल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बालञ्च मे जज्ञेन कल्पन्तां ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे परुगुंखि च मे शरीराणि च म आयुश्च मे जरा च मे जज्ञेन कल्पन्तां ज्येष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वरेखिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जज्ञेन कल्पन्तां सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिह्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे जज्ञेन कल्पन्तां ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखाश्च मे सुदिनञ्च मे जज्ञेन कल्पन्तां जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सुश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च मे जज्ञेन कल्पन्तां सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वशीयश्च मे जसश्च मे जज्ञेन कल्पन्तां ऊर्क्ष मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च म औद्भिद्यञ्च मे जज्ञेन कल्पन्तां रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे क्षितञ्च मेऽन्नञ्च मे क्षुच्च मे जज्ञेन कल्पन्तां वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथियञ्च मरिद्धञ्च मरिद्धिश्च मे कृप्तञ्च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे जज्ञेन कल्पन्तां व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जज्ञेन कल्पन्तां अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे शीशञ्च मे त्रपुच मे जज्ञेन कल्पन्तां अग्निश्च म आपश्च मे विरुधश्च म ओखधयश्च मे कृष्टपत्याश्च मे कृष्टपत्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जज्ञेन कल्पन्तां वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इत्या च मे गतिश्च मे जज्ञेन कल्पन्तां अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जज्ञेन कल्पन्तां मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता
च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जजेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जजेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च म उपागुंसुश्च मेऽन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जजेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निःकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जजेन कल्पन्ताम् श्रुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिखवणे च मे ऊतभृच्च म आधवनीयश्च मे वेदिश्च मे वरिहिश्च मे वभृतश्च मे स्वगाकारश्च मे जजेन कल्पन्ताम् अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मेऽङ्गुलयः सक्वरयो दिशश्च मे जजेन कल्पन्ताम् व्रतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे पूर्वष्ठीवे बृहद्रथान्तरे च मे जजेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जजेन कल्पन्ताम् चतुस्रश्च मे ष्टौ च मे ष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे खत्रिंशच्च मे खत्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जजेन कल्पन्ताम् त्रयविश्च मे त्रयविश्च मे द्वितीयवाट् च मे द्वितीयौहि च मे पञ्चाविश्च मे पञ्चाविश्च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाट् च मे तुर्यौहि च मे जजेन कल्पन्ताम् पष्ठवाट् च मे पष्ठौहि च म उक्षा च मे वसा च म ऋखवच्च मे वेहच्च मे नर्माश्च मे धेनुश्च मे जजेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा हने मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा यन्तेरान्मित्राय जन्तासि जमन ऊर्जे त्वा वृष्ट्यै त्वा प्रजानां त्वाधिपत्याय आयुर्जयेन कल्पतां प्राणो जयेन कल्पतां चक्षुर्जयेन कल्पता गुंसोत्रं जयेन कल्पतां वाग्जयेन कल्पतां मनो जयेन कल्पतामात्मा
जज्येन कल्पतां ब्रह्मा जज्येन कल्पतां ज्योतिर्जज्येन कल्पताग्निसूर्यजज्येन कल्पतां पृष्ठं जज्येन कल्पतां जज्यो जज्येन कल्पतां स्तोमश्च जजुश्च ऋक्षसाम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेट् स्वाहा हरिः ॐ ऋचं वाचं प्रपद्ये मनो जजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः कया नश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढा चिदारुजे वसु अभिखुणः सखीनामविता चरित्रीणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे बृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुःपदे सन्नो मित्रः संवरुणः सन्नो भवतु वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिकृतदेवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामओभिः सन्न इन्द्रा वरुणा रातहव्या सन्न इन्द्रा पूखणा वाजसा तौसमिन्द्रा सोमा सुविताय संज्युः सन्नो देवीरभिष्टय आपो भवन्तु पीतये संज्योरभिस्रवन्तु नः स्योना पृथिवीनो भवानृक्षरा निवेशनि जच्छानः सर्मसप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उसतिरिव मातरः तस्मा अरङ्गमामवो जस्यक्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृग्गुंहमामितस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते दृग्गुंहमाद्योक्ते सन्दिशि जीव्या संयोक्ते सन्दिशि जीव्या सम्मा नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैतनवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोष्मान् द्वेष्टिजं च वयं दुःखमः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात हरिः ॐ
स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओषधिकुपयो दिव्यान्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु महिजम् ॐ विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः शिवरासि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवेत्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु माहि गुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राजस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रन्तन्न आसुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि ॐ सर्वेखां वा एकवेदानागुंरसो यत्साम सर्वेखामेवैनमे तद्वेदानागुंरसेनाभिखिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर ॐ श्री साम्ब सदाशिवार्पणमस्तु।